ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಶಿವದೇವರು ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಫಲ ಕೊಡುವ ದೇವರು. ಅದರಲ್ಲೂ ಕಲಿಯುಗದಲ್ಲಿ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಫಲ ಕೊಡುವವರು ಕಾಲಭೈರವ ದೇವರು. ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಕಾಲಭೈರವ ದೇವರ ಒಂದು ಅಪರೂಪದ ಮತ್ತು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ 108 ಬಾರಿ ಕೇಳಿದರೆ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಧನಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಸಂಕಟಗಳು ಮತ್ತು ಕಷ್ಟಗಳು ನಾಶವಾಗಿ ಹೋಗ್ತವೆ. ಸಕಲ ದೋಷಗಳು ನಾಶವಾಗ್ತವೆ. ಅಭೀಷ್ಟ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳಿದರೆ ಜೀವನ ಪೂರ್ತಿ ಕಾಲಭೈರವ ದೇವರ ಕೃಪೆ ನಮ್ಮ ಮೇಲೆ ಇರುತ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಕಾಲಭೈರವ ದೇವರ ಗಾತ್ರದ ಬಗ್ಗೆ ತಿಳಿದುಕೊಳ್ಳೋಣ. ಕಾಲಭೈರವ ದೇವರ ಗಾತ್ರ ಅರುಣ ದೇವರ ರೀತಿ ಇದೆ. ಅರುಣ ದೇವರು ಸೂರ್ಯದೇವರ ಸಾರಥಿ ಮತ್ತು ಅವರು ಸೂರ್ಯದೇವರ ಪೂರ್ಣ ತೇಜ ಭೂಮಿಗೆ ಬೀಳದೇ ಇರುವ ಹಾಗೆ ನೋಡಿಕೊಳ್ಳುತ್ತಾರೆ. ಸೂರ್ಯದೇವರ ಕಿರಣಗಳನ್ನೇ ತಡೆಯುವವರ ಗಾತ್ರ ಎಷ್ಟು ದೊಡ್ಡದಿರಬಹುದು ಎಂದು ನೀವೇ ಯೋಚಿಸಿ. ಈ ಮಂತ್ರದ ಇನ್ನೊಂದು ಫಲ ಏನೆಂದರೆ, ಈ ಮಂತ್ರ ಉತ್ತಮ ಸ್ಥಾನಮಾನವನ್ನು ಕೊಡುತ್ತದೆ ಮತ್ತು ರಾಹುದೋಷದಿಂದಲೂ ಮುಕ್ತಿ ಕೊಡುತ್ತದೆ. ಈ ವಿಷಯ 90% ಜನರಿಗೆ ಗೊತ್ತಿಲ್ಲ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಹುಣ್ಣಿಮೆಯ ದಿನ ಮಾಸದ ಯಾವ ಪಕ್ಷ ನಡೆಯುತ್ತಿರುತ್ತದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಎ ಶುಕ್ಲ ಪಕ್ಷ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಗೋಪಾಲ್ ಶೆಟ್ಟಿ ಶೆಟ್ಟರ್. ಗೋಪಾಲ್ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಕಾಲಭೈರವ ದೇವರು ಯಾವ ನಗರಿಯನ್ನು ನೋಡಿಕೊಳ್ಳುತ್ತಾರೆ? A Badrinath, B Kashi, C Gulbarga, D Murudeshwar. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಕಾಲಭೈರವ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಕಾಲಭೈರವಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಸಿಂಧೂರಾರುಣಗಾತ್ರಂ ಚ ಸರ್ವಜನ್ಮ ವಿನಿರ್ಮಿತಂ ಮುಕುಟಾಗ್ರ್ಯಧರಂ ದೇವಂ ಭೈರವಂ ಪ್ರಣಮಾಮ್ಯಹಂ. ಸ ಯಾತಿ ಪರಮಂ ಸ್ಥಾನಂ ಯತ್ರ ದೇವೋ ಮಹೇಶ್ವರಃ. ಸಿಂಧೂರಾರುಣಗಾತ್ರಂ ಚ ಸರ್ವಜನ್ಮ ವಿನಿರ್ಮಿತಂ ಮುಕುಟಾಗ್ರ್ಯಧರಂ ದೇವಂ ಭೈರವಂ ಪ್ರಣಮಾಮ್ಯಹಂ. ಸ ಯಾತಿ ಪರಮಂ ಸ್ಥಾನಂ ಯತ್ರ ದೇವೋ ಮಹೇಶ್ವರಃ. ಸಿಂಧೂರಾರುಣಗಾತ್ರಂ ಚ ಸರ್ವಜನ್ಮ ವಿನಿರ್ಮಿತಂ ಮುಕುಟಾಗ್ರ್ಯಧರಂ ದೇವಂ ಭೈರವಂ ಪ್ರಣಮಾಮ್ಯಹಂ. ಸ ಯಾತಿ ಪರಮಂ ಸ್ಥಾನಂ ಯತ್ರ ದೇವೋ ಮಹೇಶ್ವರಃ. ಸಿಂಧೂರಾರುಣಗಾತ್ರಂ ಚ ಸರ್ವಜನ್ಮ ವಿನಿರ್ಮಿತಂ ಮುಕುಟಾಗ್ರ್ಯಧರಂ ದೇವಂ ಭೈರವಂ ಪ್ರಣಮಾಮ್ಯಹಂ. ಸ ಯಾತಿ ಪರಮಂ ಸ್ಥಾನಂ ಯತ್ರ ದೇವೋ ಮಹೇಶ್ವರಃ. ಸಿಂಧೂರಾರುಣಗಾತ್ರಂ ಚ ಸರ್ವಜನ್ಮ ವಿನಿರ್ಮಿತಂ ಮುಕುಟಾಗ್ರ್ಯಧರಂ ದೇವಂ ಭೈರವಂ ಪ್ರಣಮಾಮ್ಯಹಂ. ಸ ಯಾತಿ ಪರಮಂ ಸ್ಥಾನಂ ಯತ್ರ ದೇವೋ ಮಹೇಶ್ವರಃ. ಸಿಂಧೂರಾರುಣಗಾತ್ರಂ ಚ ಸರ್ವಜನ್ಮ ವಿನಿರ್ಮಿತಂ ಮುಕುಟಾಗ್ರ್ಯಧರಂ ದೇವಂ ಭೈರವಂ ಪ್ರಣಮಾಮ್ಯಹಂ. ಸ ಯಾತಿ ಪರಮಂ ಸ್ಥಾನಂ ಯತ್ರ ದೇವೋ ಮಹೇಶ್ವರಃ. ಸಿಂಧೂರಾರುಣಗಾತ್ರಂ ಚ ಸರ್ವಜನ್ಮ ವಿನಿರ್ಮಿತಂ ಮುಕುಟಾಗ್ರ್ಯಧರಂ ದೇವಂ ಭೈರವಂ ಪ್ರಣಮಾಮ್ಯಹಂ. ಸ ಯಾತಿ ಪರಮಂ ಸ್ಥಾನಂ ಯತ್ರ ದೇವೋ ಮಹೇಶ್ವರಃ. ಸಿಂಧೂರಾರುಣಗಾತ್ರಂ ಚ ಸರ್ವಜನ್ಮ ವಿನಿರ್ಮಿತಂ ಮುಕುಟಾಗ್ರ್ಯಧರಂ ದೇವಂ ಭೈರವಂ ಪ್ರಣಮಾಮ್ಯಹಂ. ಸ ಯಾತಿ ಪರಮಂ ಸ್ಥಾನಂ ಯತ್ರ ದೇವೋ ಮಹೇಶ್ವರಃ. सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं। मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। स याति परमं स्थानं यत्र देवो महेश्वरः।